मित्राणि, नमस्कारः। दशमकक्षायाः अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं संख्या इति विषयं पठामः। मित्राणि, अधः लिखितम् अनुच्छेदं ध्यानेन पठन्तु। मम विद्यालयः दिल्लीमहानगरस्य एकः आदर्शः विद्यालयः अस्ति। अस्मिन् विद्यालये एकं प्रमुखं प्रवेशद्वारम् अस्ति। एतत् सिंहद्वारं कथ्यते। 3 च सहायकानि द्वाराणि सन्ति। 4 द्वाराणि केवलं छात्राणां गमनागमनकाले एव अनावृतानि भवन्ति। अस्माकं विद्यालये एकः सुयोग्यः प्रधानाचार्यः, 2 च तस्य सहायकौ उपप्रधानाचार्यौ स्तः। विविधविषयाणां शताधिकाः शिक्षकाः सन्ति। छात्राणां संख्या 2000 विद्यते। अत्र 3 विज्ञानप्रयोगशालाः, एका च सङ्गणकप्रयोगशाला अस्ति। एवं समस्तानां प्रयोगशालानां संख्या 4 अस्ति। भाषाणां कृते अपि 3 पृथक् पृथक् विभागाः सन्ति। 3 अपि विभागेषु अनुभविनः शिक्षकाः सन्ति। अयं विद्यालयः 12 कक्षापर्यन्तः अस्ति। कतिपयासु कक्षासु 5, कतिपयासु 7 अनुभागाः सन्ति। प्रति अनुभागं 50 छात्राः सन्ति। 11, 12 च कक्षा 3 विभागेषु विभक्ता अस्ति। तत्र विज्ञानविभागः, वाणिज्यविभागः, कलाविभागः च। अस्मिन् विद्यालये 2 क्रीडाक्षेत्रे स्तः। एकं वरिष्ठेभ्यः छात्रेभ्यः, द्वितीयं च कनिष्ठेभ्यः वर्तते। विद्यालयस्य परिसरे 3 उद्यानानि सन्ति। एकस्मिन् पाटलपुष्पाणां बाहुल्यं विद्यते। 2 च अन्यानि कुसुमानि। प्रत्येकम् उद्यानेषु हरितदूर्वायाः हरितिमा जनानां मनांसि हरति। कार्यालये 3 लिपिकाः, एकश्च कार्यालयस्य अधीक्षकः अस्ति। अधीक्षकेण सर्वं कार्यं 3 लिपिकेषु विभक्तं कृतम्। कार्यालयस्य 4 लिपिकाः परस्परं सहयोगेन कार्यं कुर्वन्ति। अत एव अयं विद्यालयः अहर्निशम् उन्नतिपथं गच्छति। मित्राणि, अस्मिन् अनुच्छेदे एतानि संख्यापदानि सन्ति। 1, 1, 3, 4, 1, 2, 2000, 3, 1, 4, 3, 3, 12, 5, 50, 11, 12, 3, 2, 1, द्वितीयं, 3, एकस्मिन्, 2, 3, 1, 3, 4 इति। उपरि प्रदत्त अनुच्छेदात् स्थूलाक्षरैः मुद्रितानि संख्यावाचकानि पदानि चित्वा लिङ्गानुसारं पृथक् पृथक् तालिकासु लिखामः। अत्र पुल्लिङ्गं, स्त्रीलिङ्गं, नपुंसकलिङ्गं च इति 3 तालिकाः प्रदत्ताः सन्ति। अत्र क्रमशः यस्य शब्दस्य यत् लिङ्गम् अस्ति तत् लिङ्गसम्बन्धितालिकायां सः शब्दः लेखनीयः।
उदाहरणार्थं गद्यस्य प्रथमं वाक्यं पश्यामः। मम विद्यालयः दिल्लीमहानगरस्य एकः आदर्शः विद्यालयः अस्ति। अत्र एकः इति स्थूलाक्षरैः लिखितं पदम् अस्ति। एकः इति पदं कस्मिन् लिङ्गे अस्ति? आम्, समीचीनम्। एकः इति पदं पुल्लिङ्गे अस्ति। कथं ज्ञातं यत् एकः इति पदं पुल्लिङ्गे अस्ति इति? यतः एकः इति पदस्य विद्यालयः इति विशेष्यपदम् अपि पुल्लिङ्गे अस्ति। विशेष्यं यदि पुल्लिङ्गे भवति तर्हि विशेषणम् अपि पुल्लिङ्गे एव भवति इति वयं गतकक्षासु पठितवन्तः। वाक्ये विद्यालयः इति पदं पुल्लिङ्गे अस्ति, अतः एव तस्य विशेषणम् अपि एकः इति पुल्लिङ्गे एव अस्ति। अतः एतत् पदं पुल्लिङ्गम् इति प्रथमायां तालिकायां लिखामः। अनुच्छेदस्य अग्रिमं वाक्यम् अस्ति अस्मिन् विद्यालये एकं प्रमुखं प्रवेशद्वारम् अस्ति इति। अत्र एकम् इति संख्यावाचिपदम् अस्ति। एकम् इति पदस्य विशेष्यपदं भवति। प्रवेशद्वारम् इति विशेष्यम् अस्ति। अतः एव एकम् इति विशेषणपदमपि नपुंसकलिङ्गे अस्ति। अतः नपुंसकलिङ्गस्य तालिकायाम् एकम् इति शब्दं लिखामः। एतत् सिंहद्वारं कथ्यते। त्रीणि च सहायकानि द्वाराणि सन्ति इति अनुच्छेदस्य अग्रिमं वाक्यम् अस्ति। अत्र वयं पश्यामः यत् त्रीणि इति संख्यावाचकं पदम् अस्ति। वाक्यं दृष्ट्वा वदन्तु, त्रीणि इति संख्यावाचिनः शब्दस्य कृते किं विशेष्यपदम् अस्ति? आम्, समीचीनम्। द्वाराणि इति विशेष्यपदम् अस्ति। द्वाराणि इति विशेष्यपदं नपुंसकलिङ्गे अस्ति। अतः तस्य त्रीणि इति विशेषणपदमपि नपुंसकलिङ्गे एव भवति। अतः त्रीणि इति पदं नपुंसकलिङ्गस्य तालिकायां लिखामः। अग्रिमं वाक्यम् अस्ति चत्वारि द्वाराणि केवलं छात्राणां गमनागमनकाले एव अनावृतानि भवन्ति। अस्मिन् वाक्ये संख्यावाचिपदं किमस्ति? आम्, उत्तमम्। चत्वारि इति संख्यावाचिपदम् अस्ति। अत्रापि वयं पश्यामः यत् द्वाराणि इति विशेष्यपदं नपुंसकलिङ्गे अस्ति। अतः एव तस्य चत्वारि इति विशेषणपदमपि नपुंसकलिङ्गे एव अस्ति। एतत् पदं नपुंसकलिङ्गस्य तालिकायां स्थापयामः। अस्माकं विद्यालये एकः सुयोग्यः प्रधानाचार्यः, द्वौ च तस्य सहायकौ उपप्रधानाचार्यौ स्तः इति अग्रिमं वाक्यम् अस्ति। अस्मिन् वाक्ये द्वे संख्यापदे स्तः। प्रथमं संख्यापदम् एकः इति अस्ति। अत्र प्रधानाचार्यः इति विशेष्यपदं पुल्लिङ्गे अस्ति। अतः एकः इति संख्याविशेषणपदम् अपि पुल्लिङ्गे अस्ति। अधुना एतत् पदं पुल्लिङ्गतालिकायां स्थापयामः। वाक्ये द्वितीयं संख्यावाचिपदं द्वौ इति अस्ति। एतत् पदम् अपि पुल्लिङ्गे एव अस्ति, यतः एतस्य विशेष्यपदम् उपप्रधानाचार्यौ इति पुल्लिङ्गे अस्ति। अतः एतं पदम् अपि पुल्लिङ्गतालिकायां स्थापयामः। अग्रिमं वाक्यम् अस्ति विविधविषयाणां शताधिकाः शिक्षकाः सन्ति इति। अत्र शताधिकाः इति संख्यावाचिपदम् अस्ति। वस्तुतः अत्र शतात् इत्येव संख्यावाचिपदम् अस्ति। अत्र कथं
शतात् इति संख्यावाचिपदम् अस्ति? यतः अत्र समासः अस्ति। अत्र शतात् अधिकाः इति द्वयोः पदयोः मेलनेन शताधिकाः इति समस्तपदं जातम् अस्ति। अस्य पुस्तकस्य तृतीये अभ्यासे अस्माभिः समासाः पठिताः खलु? तर्हि शताधिकाः इति पदे कः समासः भवेत्? आम्, सम्यक्। शतात् अधिकाः इत्यत्र शतात् इति पञ्चमी विभक्तिः श्रूयते। अतः अत्र पञ्चमी तत्पुरुषसमासः शतात् इति अस्ति। शतात् इति पदं कस्मिन् लिङ्गे अस्ति? शतमूलशब्दः नपुंसकलिङ्गे अस्ति। अतः शतात् इति पदं नपुंसकलिङ्गतालिकायां स्थापयामः। अग्रिमं वाक्यम् अस्ति छात्राणां संख्या 2,000 विद्यते। पूर्वतनं वाक्यं मनसि चिन्तयित्वा वदन्तु, अत्र स्थूलपदे किं संख्यापदम् अस्ति? आम्, समीचीनम्। अत्र 2,000 इति संख्यापदम् अस्ति। यतः 2,000 इत्यत्र 2,000 अधिकाः इति पदद्वयम् अस्ति। एतत् पदमपि नपुंसकलिङ्गे भवति। अतः नपुंसकलिङ्गतालिकायां स्थापयामः। अत्र तिस्रः विज्ञानप्रयोगशालाः, एका च सङ्गणकप्रयोगशाला अस्ति इति अग्रिमं वाक्यम् अस्ति। अस्मिन् वाक्ये द्वयं संख्यावाचिपदम् अस्ति। प्रथमं स्थूलपदम् अस्ति तिस्रः इति। तिस्रः इति पदस्य किं लिङ्गम् इति ज्ञातुम् एतस्य पदस्य विशेष्यपदं पश्यामः। तिस्रः इति पदस्य विशेष्यपदं भवति विज्ञानप्रयोगशालाः इति। विज्ञानप्रयोगशालाः इति पदं स्त्रीलिङ्गे बहुवचने च अस्ति। तस्य विशेषणं तिस्रः इति पदम् अपि स्त्रीलिङ्गे एव भवति। अतः तिस्रः इति पदं स्त्रीलिङ्गतालिकायां स्थापयामः। वाक्ये अग्रिमं संख्यापदम् अस्ति एका इति। एतस्य विशेष्यपदमपि सङ्गणकप्रयोगशाला इति अस्ति। सङ्गणकप्रयोगशाला इति पदं स्त्रीलिङ्गे अस्ति। अतः एका इति विशेषणपदमपि स्त्रीलिङ्गे एव भवति। एतत् पदं स्त्रीलिङ्गतालिकायां स्थापयामः। एवं समस्तानां प्रयोगशालानां संख्या 4 अस्ति इति अग्रिमं वाक्यम् अस्ति। अत्र 4 इति संख्यापदम् अस्ति। प्रयोगशालाः इति पदं स्त्रीलिङ्गे अस्ति। अतः 4 इति पदमपि स्त्रीलिङ्गे एव भवति। अधुना एतत् पदं स्त्रीलिङ्गतालिकायां स्थापयामः। भाषाणां कृते अपि 3 पृथक् पृथक् विभागाः सन्ति। अत्र संख्यापदं 3 इति अस्ति। अत्र 3 इति विशेषणशब्दः पुल्लिङ्गे बहुवचने च अस्ति। यतः एतस्य विशेष्यपदं विभागाः इति अपि पुल्लिङ्गे बहुवचने च अस्ति। अतः एतं पदं पुल्लिङ्गतालिकायां स्थापयामः। 3 अपि विभागेषु अनुभविनः शिक्षकाः सन्ति इति अग्रिमं वाक्यम् अस्ति। अत्र अपि 3 इति संख्यापदं पुल्लिङ्गे एव अस्ति। यतः विभागेषु इति विशेष्यपदं पुल्लिङ्गे अस्ति। 3 इति पुल्लिङ्गतालिकायां लिखामः। अग्रिमं वाक्यम् अस्ति अयं विद्यालयः 12 कक्षापर्यन्तः अस्ति इति। अत्र 12 कक्षापर्यन्तः इति समस्तपदे 12 इति संख्यावाचिपदम् अस्ति। कथं ज्ञातुं शक्नुमः यत्
अत्र 12 इति संख्यावाचिपदं कस्मिन् लिङ्गे अस्ति इति? आम्, उत्तमः प्रश्नः। तन्निमित्तं समस्तपदस्य विग्रहः कर्तव्यः। अस्य पदस्य विग्रहः भवति 12शी कक्षा पर्यन्ता यस्य सः 12शी कक्षा पर्यन्तः इति। एवं वयं पश्यामः यत् अस्मिन् समस्तपदे 12शी इति रूपेण 12 इति संख्यावाचिपदं स्थितम् अस्ति। अतः एतत् पदं स्त्रीलिङ्गतालिकायां स्थापयामः। कतिपयासु कक्षासु 5, कतिपयासु 7 अनुभागाः सन्ति इति अग्रिमं वाक्यम् अस्ति। वाक्ये 5 इति 7 इति च संख्यावाचिपदद्वयम् अस्ति। एतयोः द्वयोः अपि पदयोः अनुभागाः इति विशेष्यपदं भवति। अनुभागाः इति पदं पुल्लिङ्गे अस्ति। अतः 5 इति 7 इति च विशेषणपदद्वयम् अपि पुल्लिङ्गे एव भवति। पदद्वयमपि पुल्लिङ्गतालिकायां स्थापयामः। अग्रिमं वाक्यम् अस्ति प्रति अनुभागं 50 छात्राः सन्ति इति। वाक्ये 50 इति संख्यावाचिपदम् अस्ति। अत्र छात्राः इति विशेष्यपदं पुल्लिङ्गे अस्ति। तर्हि तु 50 इति विशेषणपदमपि पुल्लिङ्गे एव अस्ति किल? नैव। अत्र 50 इति संख्यावाचिपदं पुल्लिङ्गे नास्ति। तर्हि कस्मिन् लिङ्गे अस्ति? एतत् पदं तु स्त्रीलिङ्गे अस्ति। एवं वा? एवं कथं भवति? विशेष्यपदं पुल्लिङ्गे, विशेष्यपदं स्त्रीलिङ्गे। कुत्रचित् एवम् अपि भवति, यतः 50 इति पदं नित्यस्त्रीलिङ्गे अस्ति। केषां संख्यावाचिनां शब्दानां नित्यलिङ्गं भवति इति अस्मिन्नेव अभ्यासे अग्रे पठिष्यामः। 50 इति पदं स्त्रीलिङ्गतालिकायां स्थापयामः। 11, 12 च कक्षा 3 विभागेषु विभक्ता अस्ति इति अग्रिमं वाक्यम् अस्ति। वाक्ये 11, 12, 3 इति च 3 संख्यापदानि सन्ति। प्रथमयोः संख्यापदयोः लिङ्गं स्त्रीलिङ्गम् अस्ति। किमर्थम् अत्र स्त्रीलिङ्गम् अस्ति? यतः एतयोः द्वयोः अपि पदयोः कक्षा इति विशेष्यपदम् अस्ति। कक्षा इति स्त्रीलिङ्गे अस्ति। अतः 11, 12 इत्यपि स्त्रीलिङ्गे एव भवतः। पदद्वयमपि स्त्रीलिङ्गतालिकायां स्थापयामः। 3 इति वाक्यस्य अग्रिमं संख्यापदम् अस्ति। अस्य विशेषणपदं विभागेषु इति पुल्लिङ्गे अस्ति। अतः 3 इति विशेष्यपदमपि पुल्लिङ्गे एव भवति। एतत् पदं पुल्लिङ्गतालिकायां स्थापयामः। अग्रे अस्ति अस्मिन् विद्यालये 2 क्रीडाक्षेत्रे स्तः। एकं वरिष्ठेभ्यः छात्रेभ्यः, द्वितीयं च कनिष्ठेभ्यः वर्तते इति अग्रिमं वाक्यम् अस्ति। अत्र 2, 1, द्वितीयं च इति संख्यापदानि सन्ति। तानि संख्यापदानि नपुंसकलिङ्गे सन्ति। अतः एतानि संख्यापदानि नपुंसकलिङ्गतालिकायां स्थापयामः। अग्रे वाक्यम् अस्ति विद्यालयस्य परिसरे 3 उद्यानानि सन्ति। एकस्मिन् पाटलपुष्पाणां बाहुल्यं विद्यते, द्वयोः च अन्यानि कुसुमानि इति। अत्र 3, एकस्मिन्, द्वयोः च इति संख्याशब्दाः सन्ति। एते शब्दाः नपुंसकलिङ्गे सन्ति। अतः एतान् शब्दान् नपुंसकलिङ्गतालिकायां
स्थापयामः। कार्यालये 3 लिपिकाः, एकस्य कार्यालयस्य अधीक्षकः अस्ति। अधीक्षकेण सर्वं कार्यं 3 लिपिकेषु विभक्तं कृतम्। कार्यालयस्य 4 लिपिकाः परस्परं सहयोगेन कार्यं कुर्वन्ति इति अनुच्छेदस्य वाक्यानि सन्ति। अत्र 3, 1, 3 4 च इति 4 पदानि संख्यावाचकानि सन्ति। एतानि पदानि पुल्लिङ्गे सन्ति, अतः पुल्लिङ्गतालिकायां स्थापयामः। अन्तिमे वाक्ये किमपि संख्यापदं नास्ति। एवं प्रकारेण अनुच्छेदस्य समाप्तिः भवति। एवं संख्या इति पाठस्य प्रथमः भागः अत्रैव समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।